विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं ह्रूं ह्रैं ह्रूं ह्र हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरमहावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नवैयाविनाशनम् ॐ हां ह्रीं फ्रूं ह्रैं फ्रूं हेरम्बाय नमो नमः स्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदसर्वं हि सत्त्वं मोदकप्रिय सिन्धूरारुणवर्णश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देवं च गेहं च स्वयं लक्ष्मीर्मुनुंशति